Namaste devotees. In this video I am chanting a very rare mantra named Gurupaduka Mantra. By listening to this very powerful mantra, all desires will be fulfilled quickly. Navagraha doshas will be removed, sins will be destroyed and protection will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Guru Padukabhyam Namaha. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam Bodha Pradabhyam Dhruta Mokshadabhyam Namo Namaha Shri Guru Padukabhyam. Kamadi Sarpa Vrajagarudabhyam Viveka Vairagya Nidhi Pradabhyam. बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। कामादिसर्पवृजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां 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 बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। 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 कामादिसर्पवृजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्।